ॐ श्रीमात्रे नमः। भजे श्रीचक्रमध्यस्थां दक्षिणोत्तरयोः सदा श्यामा वार्तालि संसेव्यां भवानीं ललिताम्बिकाम्। चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो पञ्चकोट्यधिराजते। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चखुराः प्रोक्ताः फलकस्तु सदाशिवः। तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्धं द्विधा भूत बभूवः। सृष्ट्यादौ तु स एवायं तदार्धाङ्गो महेश्वरः कन्दर्पदर्पनाशोऽच्छत् कोटिकन्दर्पसुन्दरः। पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपर सून्वरञ्च निजबाहुभिः। दधान षोडशाब्धोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः। शुद्धस्फटिकसङ्काश त्रिनेत्रः शीतलच्छुतिः वामाङ्के सन्निषण्णास्य देवी श्रीभुवनेश्वरी। नवरत्नगणाकीर्णा काञ्चीधामविराजिता तप्तकाञ्चनसन्नद्धै सन्नद्ध वैढूर्याङ्गदभूषणा। कनच्रीचक्रताटङ्क विटङ्कवदनाम्बुजा ललाटकान्तिविभवा विजितार्धसुधाकरा। बिम्बकान्तितिरस्कारी रथच्छद विराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना। दिव्यचूडामणिस्फारा चञ्चच्चन्द्रकसूर्यका। उज्झत्कविसमस्वच्छा नासाभरणभासुरा। चिन्ताकलम्बितस्वच्छा मुक्तागुच्छविराजिता पटीरपङ्ककर्पूरा कुङ्कुमालङ्कृतस्तनी। विचित्रविविधाकल्पा कम्बुसङ्काशकन्धरा दाडिमीफलबीजाभा दन्तपङ्क्तिविराजिता। अनर्घरत्नघटिता मुकुटाञ्चितमस्तका मत्तालिमाला विलसत् दलकाढ्यमुखाम्बुजा। कलङ्ककार्श्यनिर्मुक्ता शरश्चन्द्रनिभानना जाह्नवी सलिलावर्ता शोभिनाभिविभूषिता। माणिक्यशकलाबद्धा मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकारा नयनत्रयसुन्दरी। कल्पिताश्च महारागा पद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्ता रत्नकङ्कणशोभिता। मणिमुक्तासरापारा लसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितता प्रभाजाललसत्करा। कञ्चुकीगुम्फितापारा नानारत्नततिद्युतिः मल्लिकामोदितधम्मिल्ला मल्लिकालिसरावृता। सुवृत्तनिबिडोत्तुङ्गा कुचभारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहु च चतुष्टया। सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्याधारा सर्वस्व निर्व्याजकरुणामयी। निजसल्लापमाधुर्य विनिर्भत्सितकच्छपी कोटिकोटिरवीन्दूनां कान्तिं या बिभ्रती परा। नानासखीभिर्दासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात्परिवेष्टिता। इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तदा पुष्टिः कीर्तिः कान्तिक्षमादया। बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः। जया च विजया चैवाप्यजिता चापराजिता। नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गला नवा पीतशक्तय एतास्तु सेवन्ते यां पराम्बिकाम्। यस्यास्तु पार्श्वभागेस्तु निधीतौ शङ्खपद्मकौ नवरत्नवहानज्झस्तथा वै काञ्चनस्रवाः। सप्तधातुवहानज्झो निधिभ्यां तु विनिर्गिताः सुधा सिन्ध्वन्त गामिन्यस्ताः सर्वा नृपसत्तमा। सा देवी भुवनेशानि त्वद्वामाङ्के विराजते सर्वेश त्वं महेशस्य यत्सङ्गादेव नान्यथा। श्रीमात्रे नमः। हरिः ओं तत्सत्।